मम प्रियाः देशवासिनः नमस्कारः। नवीनैः विषयैः साकं नूतनैः प्रेरकैः उदाहरणैः सार्धं नवनवीनान् च सन्देशान् आदाय पुनरेकवारम् अहं भवद्भिः सार्धं मन की बात इति मनोगतभावान् संविभाजयितुम् आगतोऽस्मि। अपि जानन्ति भवन्तः एतस्मिन् पर्याये सर्वाधिकानि पत्राणि सन्देशाः च कं विषयमधिकृत्य मत्समक्षमागताः। एषः विषयः एतादृशः अस्ति यः इतिहासेन वर्तमानेन भविष्येण चेति त्रिभिः अपि सम्बद्धः। अहं वार्तां कुर्वन् अस्मि देशाय समर्पितस्य नूतनस्य प्रधानमन्त्री संग्रहालयस्य। एतस्मिन्नेव एप्रिल मासीये 14 दिनाङ्के बाबा साहेब अम्बेडकरस्य जन्मजयन्त्यां प्रधानमन्त्री संग्रहालयस्य लोकार्पणम् अभवत्। एषः देशस्य नागरिकेभ्यः उद्घाटितः अस्ति। एकः श्रोता अस्ति श्रीमान् सार्थक महोदयः। सार्थक महोदयः गुरुग्रामम् अधिवसति। अथ च प्रथमम् एव अवसरं प्राप्य सः प्रधानमन्त्री संग्रहालयं दृष्ट्वा आगतवान्। सार्थक महोदयः नमो ऐप् इत्यस्मिन् पटले यं सन्देशं मम कृते लिखितवान् सः अत्यन्तं रुचिकरः अस्ति। तेन लिखितं यत् सः आबहो कालात् दृश्य वार्तावाहिनीः पश्यति, वार्तापत्राणि पठति, सामाजिक संचार माध्यमैः अपि सम्पृक्तः अस्ति। अतएव सः मन्यते स्म यत् तदीयं सामान्य ज्ञानम् अपेक्षया उत्तमं स्यात्। परं यदा सः प्रधानमन्त्री संग्रहालयं गतवान् तदा सः आश्चर्यान्वितः जातः। तस्मै एवम् अभासत यत् सः स्वदेशस्य देशस्य च नेतृत्वकर्तॄणां विषये अधिकं नैव जानाति। तेन प्रधानमन्त्री संग्रहालयस्य कतिपयानाम् एतादृशानां वस्तूनां विषये लिखितं यैः तदीय जिज्ञासा वृद्धा आसीत्। यथा सः लाल बहादुर शास्त्री वर्यस्य तं चरखा इति तन्तुनिर्मितयन्त्रं दृष्ट्वा अत्यन्तं प्रसन्नः आसीत् यत् सः श्वशुरालयात् उपहाररूपेण प्राप्तवान्। सः शास्त्रीवर्यस्य लेखापुस्तकमपि दृष्टवान्। अपि च एतदपि दृष्टवान् यत् तस्य पार्श्वे कियान् न्यूनः राशिः अवशिष्यते स्म। सार्थक महोदयेन लिखितं यत् सः एतदपि न जानन् आसीत् यत् मोरारजीभाई देसाई स्वतन्त्रता संग्रामे सहभागितायाः पूर्वं गुजराते उपसमाहर्ता आसीत्। प्रशासनिक सेवायां तदीयं दीर्घकालिकं जीवनम् अवर्तत। सार्थक महोदयः चौधरी चरण सिंह महोदयस्य विषये लिखति यत् सः नैव जानाति स्म जमीन्दारी इत्यस्य उन्मूलन क्षेत्रे चौधरी चरण सिंह वर्यस्य प्रभूतं योगदानमासीत्। न एतावद् एव सः अग्रे लिखति यदा भूमि परिष्करण विषये अहं तत्र अपश्यं श्रीमान् पी.वी. नरसिंहराव वर्यः भूमि परिष्करण कार्ये अत्यधिकां गभीरां रुचिं प्रदर्शयति स्म। सार्थक महोदयः अपि एतस्मिन् संग्रहालये आगत्य एव ज्ञातवान् यत् चन्द्रशेखर वर्येण 400 किलोमीटरतः अपि अधिका ऐतिहासिकी भारतयात्रा पद्भ्यां कृता आसीत्। सः यदा संग्रहालये तानि वस्तूनि अपश्यत् यानि अटलवर्येण उपयुज्यते स्म, तदीयानि भाषणानि श्रुतानि, तदा सः गर्वसम्भरितः अजायत। सार्थक महोदयेन एतदपि उक्तं यत् एतस्मिन् संग्रहालये महात्मा गान्धिनः, सरदार पटेलस्य, डॉक्टर अम्बेडकरस्य, जयप्रकाश नारायणस्य अथ च अस्माकं प्रधानमन्त्रिणः पंडित जवाहरलाल नेहरू वर्यस्य विषये अपि अत्यन्तम् एव रुचिकर्यः सूचनाः सन्ति। सखायः देशस्य प्रधानमन्त्रिणां योगदानं स्मर्तुं स्वतन्त्रतायाः अमृत महोत्सवात् श्रेष्ठतरः समयः कः भवितुम् अर्हति। देशस्य कृते इदं गौरवास्पदं यत् स्वतन्त्रतायाः अमृत महोत्सवः जनान्दोलनरूपम् आदधाति। इतिहासं प्रति जनानां रुचिः वर्धमाना अस्ति। एतस्यां स्थितौ प्रधानमन्त्री संग्रहालयः यूनां कृते आकर्षणकेन्द्रत्वेन स्थापितः, यो हि देशस्य अमूल्यदायेन तान् संयोजयति। अन्यथापि सखायः यदा संग्रहालय विषये चर्चाः भवन्ति तदा मम मनसि भवतां कृते पृच्छाकाङ्क्षा उद्भवति। पश्यामः भवतां सामान्य ज्ञानं कीदृशमस्ति, भवान् कियत् जानन्ति। मम यवेष्ठमित्राणि भवन्तः किमु सन्नद्धाः सन्ति? कर्गदलेखनीति द्वयं गृहीतं वा? यदहं साम्प्रतं पृच्छामि तस्य उत्तराणि नमो ऐप् अथवा सामाजिक संचार माध्यमेषु #म्यूजियम क्विज इति शीर्षकेण आरोपयन्तु, अवश्यं कुर्वन्तु।
मम आग्रहः वर्तते यत् भवन्तः एतान् सर्वान् प्रश्नान् अवश्यम् उत्तरन्तु। एतेन अखिलदेशस्य जनेषु संग्रहालयान् प्रति उत्सुकता भूयसी वर्धिष्यते। अपि भवन्तः जानन्ति यत् देशस्य कस्मिन् नगरे प्रसिद्धः रेल संग्रहालयः वर्तते यत्र विगत 45 वर्षेभ्यः जनाः भारतीय रेलयानानां रिक्थदर्शनस्य अवसरं लभन्ते। अहं भवद्भ्यः एकं संकेतमपि यच्छामि। भवान् अत्र फेरी क्वीन् सैलून् ऑफ प्रिंस ऑफ वेल्स फायरलेस स्टीम लोकोमोटिव इत्यपि द्रष्टुं पारयन्ति। अपि भवन्तः जानन्ति यत् मुम्बय्यां कः संग्रहालयः अस्ति यत्र अतीव आकर्षकरूपेण मुद्राणाम् उद्भवः द्रष्टुं शक्यते। अत्र ख्रीष्टीय पूर्वं 6ठ शताब्दौ प्रचलितमुद्राभिः साकम् ई-मनी इति वैद्युदाण्विकमुद्रापि उपलब्धा अस्ति। तृतीयः प्रश्नः विरासते खालसा संग्रहालयेन सम्बद्धः अस्ति। अपि भवन्तः जानन्ति यत् पञ्जाब राज्यस्य कस्मिन् नगरे एषः संग्रहालयः स्थापितः। वाताटने तु भवन्तः सर्वे आनन्दम् अनुभवन्ति एव। अग्रिमः प्रश्नः एतेनैव सम्बद्धः अस्ति। देशस्य अन्यतमः वाताट संग्रहालयः कुत्र वर्तते? आगच्छन्तु, अहमेकं सूत्रं ददामि। अत्र यत् बृहत्तमः वाताटः स्थापितः तस्य आकारः 22 गुणात्मकेन 16 पादमितः अस्ति। अवगतं वा? यदि नैव तर्हि अन्यां सूचनां ददामि। यस्मिन् नगरे एषः स्थापितः तेन महात्मा गान्धिनः विशेष सम्बन्धः अवर्तत। बाल्ये पत्रमुद्राणां संग्रहे कस्य रुचिः न भवति, परम् अपि भवन्तः जानन्ति यत् भारते पत्रमुद्राणां राष्ट्रिय संग्रहालयः कुत्र वर्तते? अन्यं प्रश्नं पृच्छामि। गुल्शन महल इत्याख्ये भवने कः संग्रहालयः स्थापितः? भवतां कृते सूत्रमिदमस्ति यदस्मिन् संग्रहालये भवन्तः चलच्चित्रनिर्देशकः अपि भवितुम् अर्हन्ति। छविग्रहण सम्पादनादीनां विवरणमपि द्रष्टुम् अर्हन्ति। अस्तु, अपि भवन्तः एतादृक् संग्रहालय विषये जानन्ति यः भारतस्य वस्त्र सम्बद्धं दायं प्रस्तौति? अस्मिन् संग्रहालये मिनियेचर पेंटिंग्स इति सूक्ष्मचित्राणि, जैनपाण्डुलिपयः, प्रतिमादयः च वर्तन्ते। एषः संग्रहालयः विशिष्ट प्रदर्शनशैल्याः कृतेपि ज्ञायते। सखायः, प्रविधीनाम् अस्मिन् युगे एतेषाम् उत्तरान्वेषणं भवतां कृते अतीव सरलं भवेत्। मया एते प्रश्नाः पृष्टा येन अस्माकं नूतन सन्ततौ जिज्ञासा भवतु। ते एतेषां विषये पठन्तु, एतेषां च दर्शनार्थं गच्छन्तु। अद्यत्वे तु संग्रहालयानां महत्त्वम् आलक्ष्य अनेके जनाः स्वयमेव आगत्य प्रभूतदानं कुर्वन्ति। बहवः जनाः स्वीयं पुरातनसङ्ग्रहम् ऐतिहासिकवस्तून्यपि संग्रहालयेभ्यः यच्छन्ति। यदा भवान् एतत् कुर्वन्ति तदा एकदृशा तु स्वीयं सांस्कृतिकदायम् अखिलसमाजाय संविभाजयन्ति। भारतेऽपि जनाः एतत् कृते अग्रे सरन्ति। अहम् एतादृक् नूतनप्रयासान् अभिनन्दामि। अस्मिन् परिवर्तमान समये कोविड नियमावली कारणेन संग्रहालयेषु नूतनप्रणाल्यः सबलं स्वीक्रियन्ते। संग्रहालयानां वैद्युदाण्विकीकरणेऽपि अवधानं वर्धितम्। अपि भवन्तः जानन्ति यत् मे मासस्य 18 दिवसे अखिल विश्वे अन्ताराष्ट्रिय संग्रहालय दिवसः आचरिष्यते। एतम् उपलक्ष्य स्वीय युवमित्राणां कृते मम परामर्शः अस्ति यत् कथं न भवन्तः स्वीय मित्रमण्डलेन साकं कस्यचित् स्थानीय संग्रहालयस्य दर्शनार्थं गच्छन्तु। स्वीयानुभवान् भवन्तः #म्यूजियम मेमोरीज इति माध्यमेन अवश्यं संविभाजयन्तु। भवताम् आचरणेन अन्येष्वपि जनेषु संग्रहालयान् प्रति जिज्ञासा भविष्यति। मम प्रियाः देशवासिनः, आशासे यत् भवन्तः स्वीयजीवने नैकेषां संकल्पानां सन्धारणं कुर्वन्ति, तेषां च परिपूरणार्थं परिश्रमम् अपि कुर्वन्ति। सखायः, नातिचिरमेव मया एकस्य विलक्षणसङ्कल्पस्य विषये ज्ञातं यो हि वस्तुतः विशिष्टः आसीत्। अतः मया चिन्तितं यत् एषः मन की बात श्रोतृभिः साकम् अवश्यं संविभाजनीयः। सखायः, अपि भवन्तः चिन्तयितुं शक्नुवन्ति यत् कोऽपि अखिलदिनं समग्रनगरे भ्रमिष्यति परम् एकस्यापि पणस्य आदानप्रदानं भौतिकमुद्रायां न करिष्यति। अहो, मनोरञ्जकः एषः सङ्कल्पः। देहल्या पुत्रीद्वयं सागरिका प्रेक्षा च एतादृशस्य कैशलेस डे आउट इत्यस्य परीक्षणं कृतवत्यौ। सागरिका प्रेक्षा च देहल्यां यत्र कुत्रापि अगच्छतां ताभ्यां डिजिटल अर्थात वैद्युदाण्विक धनप्रदानस्य सौविध्यम् उपलब्धम्। UPI QR कोड इत्यस्य साहाय्येन ताभ्यां कुत्रापि भौतिकमुद्रा प्रयोगस्य आवश्यकता नैव अवर्तत।
वीथिभोजनालयेषु, शकटापणेषु, मार्गान्तरविपणिषु अपि ऑनलाइन ट्रांजैक्शन सौविध्यम् उपलब्धमासीत्। सखायः कोऽपि चिन्तयितुं शक्नोति यत् देहली महानगरमस्ति, अत्र एतेषां सौविध्यानाम् उपलब्धिः सुकरा भवेत्, परं साम्प्रतम् एवं नास्ति। यूपीआई इत्यस्य प्रसारः केवलं देहली सदृशेषु महानगरेषु एव सीमितः नास्ति। एकः सन्देशः मया गाजियाबादतः आनन्दिता त्रिपाठिनः अपि अधिगतः। आनन्दिता विगतसप्ताहे स्वीयपत्या साकं भ्रमणार्थम् उत्तरपूर्वीयप्रदेशेषु गतवती। ताभ्याम् असमतः मेघालयम्, अरुणाचलतः च तवाङ्गं यावत् स्वीययात्रायाः अनुभवः मह्यं प्रेषितः। भवन्तः अपि एतद् ज्ञात्वा सुखदाश्चर्यम् अनुभविष्यन्ति यद् अनेकदिवसानाम् अस्यां यात्रायां सुदूरक्षेत्रेष्वपि ताभ्यां भौतिकमुद्रायाः आवश्यकता नैव अनुभूता। येषु क्षेत्रेषु कतिपयवर्षपूर्वम् अन्तर्जालीयसम्पर्कः उपलब्धः नासीत्, तत्रापि साम्प्रतं यूपीआई माध्यमेन धनार्पणस्य सुविधा उपलब्धा अस्ति। सागरिका प्रेक्षा आनन्दितानाम् अनुभवान् आलक्ष्य भवद्भ्यः अध्यर्थयामि यत् भौतिकमुद्राविहीन भ्रमणस्य परीक्षणम् अवश्यं कुर्वन्तु। सखायः भीम यूपीआई इत्येष व्यवहारः विगतवर्षेषु तीव्रतया अस्माकम् अर्थव्यवस्थायाः अभ्यासानां च अङ्गत्वेन स्थापितः। साम्प्रतं लघुनगरेषु अधिकांश ग्रामेषु अपि जनाः यूपीआई माध्यमेन धनादानप्रदानं कुर्वन्ति। वैद्युदाण्विक अर्थव्यवस्थया देशे विशिष्टा संस्कृतिरपि उद्भवति। वीथिकोणेषु स्थापितासु लघु आपणिकासु अपि वैद्युदाण्विक धनादानप्रदानेन अधिकाधिकक्रेतृभ्यः सौविध्यप्रदानं सुकरं जातम्। तेभ्यः परिवर्तस्य समस्यापि न भवति। भवन्तः अपि स्वीय दैनन्दिनजीवने यूपीआई सौविध्यानाम् आवश्यकताः अनुभवन्तः स्युः। कुत्रापि गन्तव्यं भवेत्, मुद्राग्रहणस्य, धनागारगमनस्य, एटीएम अन्वेषणस्य समस्याः अवस्थिताः जाता। चलभाषयन्त्रेणैव सर्वविधं धनप्रदानं शक्यमस्ति। परम् अपि भवद्भिः कदाचित् चिन्तितं यत् भवन्तः एतैः स्वल्पैः ऑनलाइन इति सद्यस्कैः धनप्रेषणैः देशे कियती महती वैद्युदाण्विकी अर्थव्यवस्था सन्नद्धा अस्ति। साम्प्रतम् अस्माकं देशे प्रायः 20,000,000,000 ऑनलाइन धनादानप्रदानं प्रतिदिनं भवति। विगते मार्च मासे तु यूपीआई विनिमयः प्रायशः 10,00,000,000,000 स्तरं प्राप्तवान्। एतेन देशे सौविध्यविस्तरः तु भवत्येव, निर्व्याजतायाः परिवेशः अपि स्थाप्यते। साम्प्रतं देशे फिनटेक सम्बद्धाः स्टार्टअप्स् इति नवाचाराः अग्रे सरन्ति। अहमिच्छामि यत् यदि भवत्सकाशं डिजिटल पेमेंट इति अपि च स्टार्टअप इकोसिस्टम चेत्यस्य सामर्थ्यसम्बद्धाः अनुभवाः सन्ति तर्हि संविभाजयन्तु। भवताम् अनुभवाः अन्येषामपि देशवासिनां कृते प्रेरणाप्रदायकाः भवितुम् अर्हन्ति। मम प्रियाः देशवासिनः, प्रविधेः शक्तिः कथं सामान्यजनानां जीवनम् उन्नेतुम् अर्हति इति वयं परिवेशे सततं परिपश्यामः। प्रविधिना अन्यमपि महत्कार्यं साधितम्। एतत् कार्यं दिव्यांगजनानाम् असाधारण क्षमतानाम् उपकारः देशस्य संसारस्य च कृते प्रदानमस्ति। अस्माकं दिव्यांगाः भगिनीभ्रातरः किं कर्तुम् अर्हन्ति इत्यस्माभिः टोक्यो पैराओलम्पिक्स् स्पर्धासु परिलक्षितम्। क्रीडामिव कलासु, अध्ययनेषु, अन्येषु च क्षेत्रेषु दिव्यांगमित्राणि विस्मयम् आविरचयन्ति। यदा एतानि मित्राणि प्राविधिकीं क्षमताम् अधिगच्छन्ति तदा इतोपि उच्चतरलक्ष्यम् अधिगच्छन्ति इति कृत्वैव देशः साम्प्रतं दिव्यांगानां कृते संसाधनानां संरचनानां चोपलब्धिं सुलभां कर्तुं सततं प्रयतते। देशे अनेके स्टार्ट्अप् इति अन्याश्च संस्थाः सन्ति याः अस्यां दिशायां प्रेरणास्पदं कार्यं कुर्वन्ति। एतादृशी एव संस्था वॉइस ऑफ स्पेशली एबल्ड पीपल इत्यपि अस्ति, या साहाय्यप्रविधिक्षेत्रे नूतनावसराणाम् उपचयं करोति। ये दिव्यांगकलाकाराः सन्ति तेषां प्रतिभाम् आविश्वं प्रसारयितुम् अपि नवाचारयुतः उपक्रमः साधितः। वॉइस ऑफ स्पेशली एबल्ड पीपल इति संस्थया एतादृशानां कलाकाराणां चित्रकृतीनां वैद्युदाण्विककलावीथिः उपपादिता अस्ति। दिव्यांगमित्राणि कीदृशीनाम् असाधारण प्रतिभानाम् आकराः भवन्ति, तेषां क्षमताः कियत्यः असाधारणाः भवन्ति, एषा कलाविधिः अस्य उदाहरणं प्रस्तौति।
दिव्यांगानां जीवने कीदृशीनि प्रत्याह्वानानि भवन्ति तेषां चातिक्रमणेन एते कुत्र गन्तुं शक्नुवन्ति एतादृशानां नैकेषां विषयाणाम् अनुभवः भवन्तः एतासु कलाकृतिषु कर्तुम् अर्हन्ति। भवन्तः अपि यदि किमपि दिव्यांगमित्रं तस्य प्रतिभां वा जानन्ति तर्हि डिजिटल टेक्नोलॉजी माध्यमेन विश्वोन्मुखं कर्तुम् अर्हन्ति। येऽपि दिव्यांगजनाः सन्ति ते हि एतादृक् प्रयासेषु अवश्यं संवलिताः भवन्तु। मम प्रियाः देशवासिनः, देशस्य अधिकांशक्षेत्रेषु निदाघः अतीव जवेन वर्धमान अस्ति। वर्धमानः तापः जलसंरक्षणस्य अस्माकं दायित्वमपि तावान् एव वर्धयति। सम्भाव्यते यत्र भवन्तः स्युः तत्र जलं पर्याप्तमात्रायां भवेत्, परं ते कोटिशः जनाः अपि भवद्भिः सदैव स्मरणीयाः ये जलसङ्कटापन्नक्षेत्रेषु निवसन्ति, येषां च कृते जलस्य एकैकः बिन्दुः अमृततुल्यः भवति। सखायाः साम्प्रतं स्वतन्त्रतायाः 75तमे वर्षे अमृत महोत्सवकाले देशः यैः सङ्कल्पैः साकम् अग्रे सरति तेषु जलसंरक्षणमपि अन्यतमम् अस्ति। अमृत महोत्सवावधौ देशस्य प्रत्येकं जनपदे 75मिताः सरोवराः कारयिष्यन्ते। भवन्तः कल्पनां कुर्वन्तु यद् एतत् कियत् गभीरम् अभियानम् अस्ति। तद्दिवसः दूरे नास्ति यदा भवतां नगरे 75मिताः अमृत सरोवराः भविष्यन्ति। अहं भवद्भ्यः विशेषतश्च युवभ्यः काङ्क्षे यदेतस्य अभियानस्य सन्दर्भे जानन्तु, उत्तरदायित्वं च निर्वहन्तु। यदि भवतां क्षेत्रे स्वतन्त्रता संग्राम संबद्धः कोऽपि इतिहासः, सैनिक स्मृतिः वा अस्ति तर्हि तामपि अमृत सरोवरेण संयोजयितुं प्रयासम् आचरन्तु। मया एतद् ज्ञात्वा सुखम् अनुभूतं यद् अमृत सरोवरस्य सङ्कल्पग्रहणानन्तरं कतिपयस्थलेषु सजवं कार्यम् आरब्धम्। मया उत्तर प्रदेशस्य रामपुरस्य पटवाई ग्राम पंचायतस्य विषये सूचना अवाप्ता अस्ति। तत्र ग्राम सभायाः भूमौ स्थितः तडागः कश्मलैः अवकरैश्च पूरितः आसीत्। विगत सप्ताहेषु अतिपरिश्रमेण तत्रत्य जनानां सहकारेण स्थानीय विद्यालयस्य विद्यार्थिनां च सहयोगेन एतस्य तडागस्य उद्धारः सञ्जातः। साम्प्रतं तस्मिन् सरोवरे परिबन्धः, प्राकारः, भोजनालयः, जलधारायन्त्राणि, प्रकाशस्तम्भादयः नैकविधाः व्यवस्थाः उपपादिताः सन्ति। अहं रामपुरस्य पटवाई ग्राम पंचायताय ग्रामजनेभ्यः बालेभ्यश्च एतत् प्रयासार्थं बहुशः वर्धापनानि प्रयच्छामि। सखायः जलस्य उपलब्धता न्यूनता चेत्येते कस्यापि देशस्य प्रगतिं गतिं च निर्धारयतः। भवन्तः अपि अवधानं कृतवन्तः स्युः यत् मन की बात प्रसारणे अहं स्वच्छता सदृशैः विषयैः सह वारं वारं जलसंरक्षणस्य विषये अवश्यं वदामि। अस्माकं तु ग्रन्थेषु स्पष्टरूपेण उक्तम् अस्ति, पानीयं परमं लोके जीवानां जीवनं स्मृतम् इत्युक्ते संसारे जलमेव प्रत्येकं जीवस्य जीवनस्य आधारः अस्ति, किञ्च जलमेव सर्वाधिकं महत् संसाधनमपि अस्ति। अतः एव अस्माकं पूर्वजाः जलसंरक्षणाय अधिकं महत्त्वं कल्पितवन्तः। वेदेभ्यः आरभ्य पुराणानि यावत् प्रत्येकस्मिन् स्थले जलसंरक्षणं, तडाग सरोवरादीनां च निर्माणं मनुष्यस्य सामाजिकम् आध्यात्मिकं च कर्तव्यम् इत्युक्तम् अस्ति। वाल्मीकि रामायणे जलस्रोतसां संयोजने जलसंरक्षणे च विशेष महत्त्वं प्रदत्तं वर्तते। एतेनेव प्रकारेण छात्राः जानानाः स्युः यत् सिन्धु सरस्वत्योः हडप्पा सभ्यतायाः च कालेपि भारते जलम् अधिकृत्य अभियान्त्रिकी कियती विकसिता भवति स्म। नगरे जलस्रोतसां परस्परम् अन्तःसंयोजन प्रणाली भवति स्म, किञ्च अयं सः कालः आसीत् यदा जनसंख्या तावती न आसीत्, प्राकृतिकसंसाधनानां न्यूनता अपि न आसीत्, कयाचित् दृष्ट्या विपुलता आसीत्। तथापि जलसंरक्षणम् अधिकृत्य तदानीं जागरूकता अत्यन्तम् अधिका आसीत्। परन्तु अद्य स्थितिः एतद् विपरीता वर्तते। मम भवत्सु सर्वेषु आग्रहः अस्ति, भवन्तः स्वक्षेत्रस्य एतादृशानां प्राचीनानां तडागानां, कूपानां, सरोवराणां च विषये जानन्तु। अमृत सरोवराभियानस्य कारणेन जलसंरक्षणेन सहैव भवतः क्षेत्रस्य अभिज्ञानम् अपि भविष्यति। अनेन नगरेषु वसतिषु च स्थानीय पर्यटनस्थलानि अपि विकसितानि भविष्यन्ति। जनेभ्यः भ्रमणाय सञ्चलनाय च एकं स्थलमपि लप्स्यते। सखायः जलेन युक्तः प्रत्येकं प्रयत्नः अस्माकं भविष्यकालेन सह सम्बद्धः अस्ति। अस्मिन् समग्र समाजस्य दायित्वं भवति। एतदर्थं नैकेभ्यः शताब्देभ्यः विभिन्नः समाजः पार्थक्येन प्रयत्नान् करोति।
उदाहरणार्थं कच्छरणम् इत्यस्य काचित् जनजातिः मालधारी इति जलसंरक्षणाय वृदास नाम्नीं पद्धतिं प्रयुङ्क्ते। एतदन्तर्गतं लघवः कूपाः निर्मीयन्ते, तेषां रक्षणाय समीपे वृक्षाः पादपाः वा आरोप्यन्ते। अनेन प्रकारेण मध्यप्रदेशस्य भीलजातिः स्वीयाम् एकाम् ऐतिहासिकीं परम्परां हलमा इत्येतां जलसंरक्षणाय प्रयुक्तवन्तः। एतस्याः परम्परायाः अन्तर्गतत्वेन अस्याः जनजातेः जनाः जलसम्बद्धायाः समस्यायाः निवारणाय एकस्मिन् स्थाने एकत्रिताः भवन्ति। हलमा परम्परया प्राप्तानां परामर्शानां कारणेन अस्मिन् क्षेत्रे जलस्य संकटं न्यूनं सञ्जातं, किञ्च भूजलस्तरः अपि वर्धते। सखायः एतादृशः एव कर्तव्यभावः यदि सर्वेषां मनस्सु आगच्छेत् तर्हि जलसम्बद्धानां महतां पन्थाह्वानानां समाधानं भवितुम् अर्हति। आगच्छेम स्वतन्त्रतायाः अमृत महोत्सवे वयं जलसंरक्षणाय जीवनसंरक्षणाय च सङ्कल्पं कुर्याम। वयं प्रतिबिन्दुजलं प्रत्येकं जीवनं च रक्षेम। मम प्रियाः देशवासिनः, भवन्तः दृष्टवन्तः स्युः यत् कतिपयेभ्यः दिनेभ्यः पूर्वम् अहं स्वस्य युवमित्रैः छात्रैः सह परीक्षाविषयिणीं चर्चां कृतवान्। अस्याः चर्चायाः सन्दर्भे कतिपयाः छात्राः उक्तवन्तः यत् परीक्षायां ते गणितात् भयम् अनुभवन्ति। एतादृशानि एव कानिचन वृत्तानि छात्राः मह्यं स्वीयसन्देशरूपेण प्रेषितवन्तः। तदानीमेव अहं निश्चितवान् यत् अस्मिन् पर्याये गणितविषये मन की बात कार्यक्रमे अवश्यं चर्चां करिष्यामि। सखायः, गणितं तु एतादृशः विषयः अस्ति यमधिकृत्य अस्माभिः भारतीयैः अत्यन्तं सहजतया भवितव्यम्। वस्तुतः गणितम् अधिकृत्य सम्पूर्ण विश्वस्मै सर्वाधिकम् अनुसन्धानं योगदानं च भारतीयाः जनाः कृतवन्तः। शून्यम् इत्युक्ते जीरो इत्यस्य आविष्कारस्य महत्त्वस्य च विषये भवन्तः सर्वे श्रुतवन्तः स्युः। भवन्तः एवमपि शृण्वन्ति यत् यदि शून्यम् इत्यस्य आविष्कारः न अभविष्यत् तर्हि प्रायशः विश्वस्य एतावतीं वैज्ञानिकप्रगतिम् अपि द्रष्टुं न अशक्ष्याम। गणनायाः आरभ्य संगणकं यावत् सर्वेपि वैज्ञानिकाः आविष्काराः शून्याधारिताः सन्ति। भारतस्य गणितज्ञाः विद्वांसः तु एवं लिखितवन्तः यत् किञ्चित् वस्तु तत्सर्वं गणितेन विना नहि। तन्नाम अस्मिन् ब्रह्माण्डे यत्किमपि अस्ति तत्सर्वं गणिताधारितं वर्तते। भवन्तः विज्ञानस्य अध्ययनं यदि स्मरिष्यन्ति तर्हि एतस्य तात्पर्यम् अवगमिष्यन्ति। विज्ञानस्य प्रत्येकं सिद्धान्तः गणितीय सूत्रेण एव अभिव्यक्तः भवति। न्यूटन महोदयस्य नियमाः सन्तु उत प्रसिद्धानि समीकरणानि, ऐन्स्टाइन् महोदयस्य ब्रह्माण्डेन सम्बद्धं सर्वमपि विज्ञानं गणितमेव खलु। अधुना तु वैज्ञानिकाः अपि प्रत्येकं वस्तुनः सिद्धान्तः इत्यस्य अपि चर्चां कुर्वन्ति। तन्नाम किञ्चन तादृशं सूत्रमेकं येन ब्रह्माण्डस्य प्रत्येकं वस्तुनः अभिव्यक्तिः कर्तुं शक्यते। गणितस्य साहाय्येन वैज्ञानिकावगमनस्य एतावती विस्तृता कल्पना अस्माकं ऋषयः सर्वदैव कृतवन्तः। वयं यदि शून्यस्य आविष्कारं कृतवन्तः तर्हि तेन सहैव अनन्तम् अपि अभिव्यक्तवन्तः। सामान्य दैनन्दिन वार्तालापे यदा वयं संख्यायाः विषये चर्चां कुर्मः तर्हि मिलियन, बिलियन, ट्रिलियन यावत् वदामः, चिन्तयामः च। परन्तु वेदेषु भारतीय गणिते च या गणना अत्यन्तम् अग्रे यावत् अस्ति। अस्माकं देशे अत्यन्तं पुरातनः श्लोकः प्रचलितः वर्तते। एकं दशं शतं चैव सहस्रम् अयुतं तथा लक्षं च नियुतं चैव कोटिः अर्बुदम् एव च वृन्दं खर्वो निखर्वः च शङ्खः पद्मः च सागरः अन्त्यं मध्यं परार्धः च दशवृद्ध्या यथाक्रमम्। अस्मिन् श्लोके संख्यायाः क्रमः वर्णितः विद्यते। यथा हि एकं दश शतं सहस्रम् अयुतं च लक्षं नियुतं कोटिः च। एवं प्रकारेण एषा संख्या अग्रे प्रचलति शङ्खं पद्मं सागरं च यावत्। एकस्य सागरस्य आशयः भवति यत् 10 इत्यस्य 57 गुणितं। न केवलम् एतावत् अपितु ओघ महोघ सदृशी संख्याः अपि भवन्ति। एकः महोघः भवति 10 इत्यस्य 62 गुणितं। तन्नाम एकस्य अग्रे 62 शून्यानि। वयम् एतावत्याः बृहत्याः संख्यायाः कल्पनां मस्तिष्के कुर्मः चेत् काठिन्यं भवति। परन्तु भारतीयगणिते तस्याः प्रयोगः सहस्रं वर्षेभ्यः प्रचलति। अधुना कतिपयेभ्यः दिनेभ्यः पूर्वं मया
इंटेल संस्थाया मुख्य कार्यकारी अधिकारी मिलितः सः मह्यम् एकां योजनां प्रदत्तवान्। तत्रापि वामन अवतारस्य माध्यमेन गणनायाः मापनस्य वा एतादृश्याः कस्याश्चित् भारतीयपद्धतेः चित्रणं कृतम्। इंटेल इत्यस्य नाम्नः उल्लेखे सति संगणकं भवतां मस्तिष्के स्वतः आगतः स्यात्। संगणकीय भाषायां भवन्तः बाइनरी प्रणाली विषये अपि श्रुतवन्तः स्युः, परन्तु अस्माकं देशे आचार्य पिंगल सदृशः ऋषिः जातः यः बाइनरी इत्यस्य कल्पनां कृतवान् आसीत्। अनेनैव प्रकारेण आर्यभट्टाद् आरभ्य रामानुजन सदृशाः गणितज्ञाः यावत् गणितस्य अनेकेषां सिद्धान्तानां विषये अस्माकं देशे कार्यं जातं वर्तते। सखायः अस्माकं भारतीयानां कृते गणितं कदापि कठिनविषयः नासीत्। अस्य महदेकं कारणम् अस्माकं वैदिकगणितमपि वर्तते। आधुनिककाले वैदिकगणितविषयकं श्रेयः अवाप्यते श्री भारती कृष्णतीर्थजी महाराजाय। सः गणनायाः प्राचीनां परम्पराम् उज्जीवितवान्, तां च वैदिकगणितमित्यपि नाम प्रदत्तम्। वैदिकगणितस्य सर्वाधिकः विशिष्टः कर्ता विषयः एषः अस्ति यत् अस्य माध्यमेन कठिनातिकठिनामपि गणनाम् अत्यन्तं सरलतया मनस्सु कर्तुं शक्नोति। अद्यत्वे सामाजिक संचार माध्यमेषु वैदिकगणितम् अवगन्तॄणाम् अनेकेषां दृश्याङ्कनचित्राणि भवन्तः दृष्टवन्तः स्युः। अद्य मन की बात इत्यत्र वैदिकगणितं शिक्षयितुम् एकम् एतादृशमेव मित्रम् अस्माभिः सह अपि संयुक्तः भवति। एषः मित्रमस्ति कोलकातायाः गौरव टेकरीवाल वर्यः। सः च सार्धद्विवर्षाभ्यां वैदिक गणितस्थम् अभियानमेतत् अत्यन्तं समर्पणभावेन अग्रे वर्धापयति। आगच्छाम तेन सहैव किञ्चित् संवादं कुर्मः। मोदीवर्यः: गौरव महोदय नमस्ते। गौरवः: नमस्ते श्रीमन् मोदीवर्यः। अहं श्रुतवान् यत् भवान् वैदिक गणिते महती रुचिम् आवहति, बहु किमपि करोति। पूर्वं तु भवतः विषये ज्ञातुम् इच्छामि, अनन्तरं च अस्मिन् विषये भवतः रुचिः कीदृशी अस्ति तस्मिन् विषये किञ्चित् मां वदतु। गौरवः: श्रीमन्, अहं 20 वर्षेभ्यः पूर्वं बिजनेस स्कूल निमित्तम् आवेदनं करोमि स्म। तदा तत्सम्बद्धा स्पर्धात्मिका परीक्षा भवति स्म, यस्याः नाम अस्ति कैट। तस्याम् अनेके प्रश्नाः गणितसम्बद्धाः भवन्ति स्म। अल्पेन एव कालेन तेषां प्रश्नानां समाधानं करणीयं भवति स्म। मम माता मह्यं पुस्तकम् एकम् आनीय दत्तवती, यस्य नाम आसीत् वैदिकगणितम्। भारती कृष्णतीर्थ महाराजः पुस्तकं लिखितवान्। तस्मिन् च 16 सूत्राणि दत्तानि, यत्र गणितस्य समाधानम् अत्यन्तं सरलरीत्या महता वेगेन च भवति स्म। यदा अहं तत् पठितवान् तदा मह्यं महती प्रेरणा लब्धा। तदनु मम रुचिः गणिते समुत्पन्ना। अहम् अवगतवान् यत् यस्मै विषयाय भारतस्य योगदानं वर्तते, यश्च अस्माकं निधिः वर्तते, सः विश्वस्मिन् सर्वत्र प्रापयितुं शक्यते। तदा आरभ्य एतत् महत् उद्देश्येन अङ्गीकृतं यत् वैदिकगणितं विश्वस्य कोणं प्रति प्रापयेम, यतः गणितस्य भयं प्रत्येकं जनं पीडयति। वैदिकगणितात् सरलम् इतोपि किं भवितुं शक्यते। मोदीवर्यः: कतिभ्यः वर्षेभ्यः भवान् अत्र कार्याणि करोति। गौरवः: मम अद्यावधि 20 वर्षाणि अतीतानि श्रीमन्। मोदीवर्यः: इतोपि जागरूकतायै किं करोति, कान् प्रयोगान् करोति, जनानां समीपं कथं गच्छति। गौरवः: वयं विद्यालयान् गच्छामः, वयम् आभासीय माध्यमेन शिक्षां प्रयच्छामः। अस्माकं संस्थायाः नाम वैदिक मैथ्स फोरम इंडिया अस्ति। तस्याः संस्थायाः माध्यमेन वयं 24 घण्टाः यावत् वैदिकगणितं पाठयामः श्रीमन्। मोदीवर्यः: गौरव महोदय, भवान् तु जानाति यत् अहं निरन्तरं बालैः सह वार्तालापं कर्तुम् इच्छामि, तदर्थम् अवसरम् अपि मृगयामि। परीक्षायोद्धीन् तु अहं सर्वदा एकेन प्रकारेण सामाजिकान् कृतवान् अस्मि। ममापि अनुभवः अस्ति यत् आधिक्येन यदा बालैः सह संवादं करोमि तदा गणितस्य नाम्नः श्रवणमात्रेण एव ते पलायन्ते। मम प्रयत्नः एषः एव अस्ति यत् कारणं विना यत् वृथा भयम् उत्पन्नं तद् दूरीकरणीयम्। किञ्च लघ्वी प्रविधिविधिः यथा परम्परया अस्ति, या च भारतस्य गणितस्य च विषये नूतनं नास्ति। प्रायशः विश्वस्मिन् पुरातनीषु परम्परासु भारतस्य पार्श्वे गणितस्य परम्परा वर्तते। तर्हि परीक्षायोद्धृभ्यः भयनिवारणं करणीयं। तर्हि भवान् तान् किं कथयिष्यति। गौरवः: महोदय, एतत्तु सर्वतः अधिकम् उपयोगी अस्ति। बालेभ्यः
यतो हि प्रत्येकं गृहे बालानां मनस्सु विद्यमानं परीक्षाभयं दूरं गतम् अस्ति। परीक्षाभ्यः बालाः विद्यालयात् बहिः अतिरिक्तकक्षाः स्वीकुर्वन्ति। पितरौ चिन्तितौ भवतः, शिक्षकाः अपि चिन्तिताः भवन्ति। परं च वैदिकगणितेन एताः सर्वाः समस्याः अपक्षीयन्ते। एतस्य साधारणगणितस्य अपेक्षया वैदिकगणितं प्रतिशतं 1500 तीव्रम् अस्ति। अथ च एतेन बालेषु अत्यात्मविश्वासः आयाति, मस्तिष्कम् अपि तीव्रं चलति। यथा वयं वैदिकगणितेन सह योगमपि आरब्धवन्तः, येन बालाः स्वेच्छया नेत्रे निमील्य अपि वैदिकगणितपद्धत्या गणनां कर्तुं शक्नुवन्ति। मोदीवर्य, वस्तुतः ध्यानस्य या परम्परा अस्ति तस्यामपि अनेन प्रकारेण गणनं ध्यानस्य कश्चन प्राथमिकः पाठः भवति। गौरवः, सत्यं महोदय। भवतु गौरववर्य, मह्यम् एतत् अत्यन्तम् अरोचत। अथ भवता लक्षान्वितः भूत्वा एतत् कार्यं स्वीकृतम्। अथ विशेषतया भवतः माता अभिनन्दनीया, या सम्यक् गुरुरूपा भवन्तम् एतत् मार्गम् आनीतवती। अपि च अद्य भवान् लक्षशः बालान् तं मार्गं नयन् अस्ति। मम परतया भवते बहुशः शुभकामनाः। गौरवः, धन्यवादाः महोदय। अहं भवते कृतज्ञतावचनं प्रकटयामि श्रीमन्, यत् वैदिकगणिताय भवान् विशिष्टपदं चिन्तयन् मां चितवान्। श्रीमन्, एतदर्थं वयं कृतज्ञाः स्मः। मोदीवर्यः, बहुशः धन्यवादाः, नमस्कारः। गौरवः, नमस्ते महोदयः। सखायः, गौरववर्येण अत्यन्तम् उत्तमरीत्या सूचितं यत् वैदिकगणितं कथं गणितस्य कठिनताः अपसार्य आनन्दयुतं करोति। न एतावद् एव, वैदिकगणितेन भवन्तः बृहतीः वैज्ञानिकसमस्याः अपि समाधातुं शक्नुवन्ति। इच्छामि यत् सर्वे मातृपितरः स्वबालान् वैदिकगणितम् अवश्यं शिक्षयेयुः। एतेन तेषाम् आत्मविश्वासः तु वर्धिष्यते एव, तेषां मस्तिष्कस्य विश्लेषणक्षमताः अपि वर्धिष्यन्ते। अथ एवमपि गणितम् आलक्ष्य केषुचित् बालेषु किञ्चित् अपि भयं भवति, तद्भयम् अपि पूर्णतया समाप्तं भविष्यति। मम प्रियाः देशवासिनः, मन की बात कार्यक्रमे अद्य संग्रहालयात् आरभ्य गणितं यावत् अनेकेषु ज्ञानवर्धक विषयेषु चर्चा जाता। एते सर्वे विषयाः भवतां परामर्शैः एव मन की बात कार्यक्रमस्य भागभूताः भवन्ति। एवं प्रकारेण एव भवन्तः मह्यं भविष्येपि स्वपरामर्शान् नमो ऐप अथ माइगोव माध्यमाभ्यां प्रेषयन्तः भवन्तु। आगामीषु दिनेषु देशे ईद पर्व अपि आगम्यमानम् अस्ति। मे मासस्य तृतीये दिने अक्षय तृतीया, भगवतः परशुरामस्य जयन्ती अपि आमानयिष्यते। कतिपय दिनानन्तरम् एव वैशाख बुद्ध पूर्णिमा पर्व अपि आगमिष्यति। एतानि सर्वाणि अपि पर्वाणि संयम, पवित्रता, दान, सौहार्दानां पर्वाणि सन्ति। भवद्भ्यः सर्वेभ्यः एतेषां पर्वणां कृते अग्रिम शुभकामनाः। एतानि पर्वाणि अत्यन्तम् उल्लासेन, सौहार्देन च आमानयन्तु। एतेषु सर्वेषु आनन्दोत्सवेषु भवद्भिः कोरोना संक्रमणात् सतर्कैः भवितव्यम्। मुखनासिकयोः आवरकप्रयोगः, नियतकालावधौ प्रतिवारं हस्तप्रक्षालनं, संरक्षणाय अन्येपि ये आवश्यकाः उपायाः सन्ति ते भवद्भिः अवश्यम् अनुपालनीयाः। आगामिनि क्रमे मन की बात कार्यक्रमे वयं पुनः मेलिष्यामः। तथा च भवद्भिः प्रेषितान् काञ्चन अपरान् अपि नवीनान् विषयान् चर्चयिष्यामः। तावत्पर्यन्तं सौप्रस्थानिकं स्वीकुर्मः। भूयांसो धन्यवादाः।